ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। नारायणीयं दशकं 4 श्लोका 7। तत् समास्वदन तत् समास्वदन तत् समास्वदन रूपिणीं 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 तत् समास्वदन रूपिणीं तत् समास्वदन रूपिणीं तत् समास्वदन रूपिणीं स्थितिं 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 तत् समास्वदन रूपिणीं स्थितिं तत् समास्वदन रूपिणीं स्थितिं तत् समास्वदन रूपिणीं स्थितिं त्वत् समाधिं त्वत् समाधिं त्वत् समाधिं अयि विश्वनायक अयि विश्वनायक अयि विश्वनायक त्वत् समाधिमयि त्वत् समाधिमयि त्वत् समाधिमयि विश्वनायक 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 त्वत् समाधिमयि विश्वनायक त्वत् समाधिमयि विश्वनायक त्वत् समाधिमयि विश्वनायक तत् समास्वदन रूपिणीं स्थितिं तत् समास्वदन रूपिणीं स्थितिं तत् समास्वदन रूपिणीं स्थितिं त्वत् समाधिमयि विश्वनायक त्वत् समाधिमयि विश्वनायक तत् समास्वदन रूपिणीं स्थितिं त्वत् समाधिमयि विश्वनायक तत् समास्वदन रूपिणीं स्थितिं त्वत् समाधिमयि विश्वनायक आश्रिताः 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 पुनः अतः पुनः अतः पुनः अतः पुनरतः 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 परिच्युतौ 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 आश्रिताः पुनरतः आश्रिताः पुनरतः आश्रिताः पुनरतः परिच्युतौ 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 आश्रिताः पुनरतः परिच्युतौ आश्रिताः पुनरतः परिच्युतौ आश्रिताः पुनरतः परिच्युतौ आरभेमहि च आरभेमहि च आरभेमहि च धारणा आधिकं धारणा आधिकं धारणा आधिकं धारणाधिकं धारणाधिकं धारणाधिकम् आरभेमहि च धारणाधिकम् आरभेमहि च धारणाधिकम् आरभेमहि च धारणाधिकम् आश्रिता पुनरतः परिच्युतौ आश्रिताः पुनरतः परिच्युतौ आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् आरभेमहि च धारणाधिकम् आरभेमहि च धारणाधिकम् आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् तत् समास्वदन रूपिणीं स्थितिं त्वत् समाधिमयि विश्वनायक तत् समास्वदन रूपिणीं स्थितिं त्वत् समाधिमयि विश्वनायक तत् समास्वदन रूपिणीं स्थितिं त्वत् समाधिमयि विश्वनायक आश्रिता पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम् तत्समास्वदन रूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणाधिकम्
तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम्